ॐ अग्ने नय सुपथाराये अस्मान् विश्वानि देव वजुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठां तेन मौक्तिं विधेम। ॐ एवस्य त्वा ऊष्णोस्ताभ्याम् अश्विनोर्भैषज्येन ॐ श्रियै यशसे बलाय ॐ अग्नाय हि वीतये गृणानो हव्यदातये निहोता सत्सि बर्हिषि आवाजस्य संगथे ॐ आप्यायस्व समेतुत विश्वतः सोमवृष्टिजं भवावाजस्य संगथे अभी डालिए शुगर। पधराओ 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 शुगर पधराओ। वाह अभी बंद करो दुकान, ये बंद करो। सही राइट हैंड में। हाँ बस हो गया। शुगर डालो, केसर डालो, केसर केसर डालो केसर। हाँ अच्छी तरह से और भी पूरा डाल दो जो भी है केसर। बधु केसर बधु स्वजां चन्द्रां हिरण्मयीर्लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषारहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताविहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीभिगुं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधरुषान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममागोतिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य महिश्रीश्रयतां युजः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि जिक्लीतवस मे गृहे निजदेवीं मातरग्रश्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं इङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान्
विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रियै जातः श्रियः निर्याय श्रियं वयोजनितृभ्यो दधातु श्रियं वसानामृतत्वमायन् भवन्ति सद्यः समिधामि तद्योरे श्रिय एवैनन्दश्रियामा दधाति संततमृजावषट्कृत्यगुं सन्धत्तगुं सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि शुगर तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् हरिः ॐ मागोतिं वाचः सत्यमशीमहि पशूनां नीचे थोड़ा कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आवसृजन्तु स्निग्धानि चिक्लीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्राण्यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रविद्येयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह्वये हो गए क्या बहुत है ये पास रखना चाहिए पूरा एक ही करना मगरसां प्रभासां यशसा ज्वलन्ति श्रियं लोके देवदृष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेण आदित्यवर्णे तपसो निजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुगन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उभैरुवां देवसखः कीर्तिश्च मणिना सह प्रारब्धोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे श्रुत्पिपासावलाञ्ज्येष्ठावलक्ष्मीर्माशयाम्य साथ में सर्वान् निर्मलमे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गरीषिणी ईश्वरीगुं सर्वभूतानां तामिं वासय मे कुले मातरं पद्ममालिनीम् आवसृजन्तु स्निग्धानि चिक्लीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यष्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीश्चातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विद्येयं पुरुषानहम् यशुचिश्रयतो भूत्वा जुहुयाराज्यमन्वहम् सूक्तं पञ्चदशं च श्रीरामः सततं जपेत् पद्मानने पद्मपूरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे
पुत्रपौत्रधनं धान्यम् हस्त्यश्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् धनमग्निर्धनं वायुर्धनं धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनं